Welcome to EPG Pathashala. EPG Pathashalayaam Bhavatam Samesham Hardam Swagatam Vyaharan. Aham B.V. Venkataramanah Karnataka Samskrita Vishwavidyalaye Sahacharya Padam Alankurvanah Idanim Bhavatam Puratah Shakti Prakaranam Adhikriptya Kinchidupasthapayitum Atragatosmi. Priya Chhatraha भवताम आचार्य कक्षा पाठ्यक्रमे शक्ति लक्षणा व्यंजना प्रकरणान्यधिकृत्य यत् पत्रमस्ति तस्मिन् पत्रे शक्ति प्रकरणमधिकृत्य भवता एतावत्पर्यन्तं त्रयः पाठाः श्रुताः। त्रिषु पाठेषु प्रथमे पाठे शक्तिस्वरूपम् अधिकृत्य विचारः अवबुद्धः, द्वितीये च तद्ग्राहकं किमिति शक्तिग्राहकमधिकृत्य विचारः कृतः, तृतीये तु शक्तिविषये कौस्तुभमतनिरासः ज्ञातः। तत्रैव प्रसंगे शब्दार्थयोः संकेतस्य अर्थात् तादात्म्यस्य स्वरूपं किं, तन्मूलभूताभ्यासे प्रमाणं किम् इत्यादि विचारोऽपि ज्ञातः। आहत्य पदपदार्थयोर्मध्ये वाच्यवाचकभावापरपर्याया शक्तिः सम्बन्धः, तस्य च सम्बन्धस्य ग्रहः घटोऽयम् इति तादात्म्यात् अर्थात् संकेतात् भवति। तस्य च संकेतस्य मूलं शब्दार्थयोर्मध्ये विद्यमानः अभ्यासः, स च अभ्यासः ईश्वरकृत एवेति पाठत्रयस्य सारभूतः अंशः एतावत्पर्यन्तं भवता ज्ञातः। इदानीम् अस्मिन् पाठे यतो हि गतपाठे भवता संकेतग्रहः शक्तिग्राहकः इति ज्ञातं, घटोऽयम् इति तादात्म्यं यः संकेतो वर्तते स एव शक्तिं ग्राहयति इति भवता ज्ञातमस्ति। तर्हि अयं संकेतः कथं ज्ञायते, संकेतग्रहः कथं जायते इति इदानीम् अस्मिन् पाठे संकेतस्यैव ग्रहः कथं भवति इति निरूपयितुं वयम् उद्युताः। तस्मात् अस्य पाठस्य संकेतग्रहप्रक्रिया इति शीर्षकमपि अस्माभिः प्रदत्तमस्ति। पाठस्य अस्य शीर्षकं यद्यपि मया उक्तं संकेतग्रहप्रक्रिया इति प्रदत्तमस्तीति, तथापि तादृशशीर्षकनिर्धारणे महान् क्लेशोऽस्ति। यतो हि शीर्षक अनुगुणं विषयाः अस्मिन् पाठे न भवेयुः। विगते पाठे शब्दार्थयोः तादात्म्याङ्गीकारे तस्य वाचकः प्रणवः इति षष्ठीघटितप्रयोगो न स्यात् इति दूषणमुद्भाव्य तत्परिहाराय आरोपिताभेदघटिततादात्म्यस्वरूपं स्वीकृतं। तथा सति अभेदस्य आरोपितत्वात् वास्तविकत्वाभावात् वास्तवं भेदमादाय षष्ठी उपपादयितुं शक्यते इति। किन्तु प्रकृते पाठे वास्तवम् अभेदमादायापि सदोषः परिहर्तुं शक्यते इत्यारभ्य संकेताख्यतादात्म्यस्य ग्रहः कथं जायते इति विचारः, स्फोटविचारः, तत्प्रसंगे वाक्यपदीयकारिकाणां विवरणम् इत्यादिकं सर्वं पाठेऽस्मिन् उपलभ्यते। तस्मात् संकेतग्रहप्रक्रिया इति शीर्षके सत्यपि केवलं तन्मात्रबोधनम् अस्य पाठस्य उद्देश्यं नास्ति। एवं प्रासंगिकाः अनेके विचाराः अस्मिन् पाठे भवता ज्ञातुं शक्यन्ते। एवमेव परापश्यन्ति मध्यमा वैखरीति शब्दब्रह्मणः परावाचः यः विभागः वर्तते तद्विभागप्रदर्शनमपि अत्र पाठे भवता द्रष्टुं शक्यते। अतः किमस्य पाठस्य शीर्षकम् इति निर्णये वस्तुतः क्लेशः अनुभूयते एव। यत्किञ्चित् शीर्षके प्रदत्ते
तच्छ्रुत्वा पाठस्यास्य उद्देश्यानि अनुमातुमपि न शक्यन्ते यतोहि इदानीमेव मयोक्तरीत्या पाठस्य उद्देश्यानि विभिन्नानि वर्तन्ते प्रासंगिकानि च वर्तन्ते। एवञ्च अत्र पाठे छात्राः एतावत्पर्यन्तं यदुक्तं तान् सर्वान् अधिकृत्य ज्ञास्यन्ति इति तत्सर्वस्य बोधनमेवास्य पाठस्य मुख्यम् उद्देश्यम् इति भवता ज्ञातव्यम्। यथा इदानीं मया उक्तम् अनेके विषयाः अस्मिन् पाठे अन्तर्भूताः इति, तत्र प्राथमिकः अंशः तादात्म्यं वास्तवाभेदघटितम् इत्ययम् अंशः। विगते पाठे ततः प्राक्तनपाठे च तादात्म्यस्वरूपं निष्कृष्य प्रतिपादितम्। यदि तत्स्वरूपनिश्चयः न कृतश्चेत् तर्हि तादात्म्यमिति शब्दस्य अभेदे प्रसिद्धत्वात् शब्दार्थयोः तादात्म्यमित्यस्य शब्दार्थयोरभेद इत्यर्थे पर्यवसानं भवति। तथा सति अग्निशब्दोच्चारणे मुखे दाहापत्तिः स्यात् अग्नीति वर्णानुपूर्व्याः तदर्थस्य अनलस्य च अभेदात्। अतः तादात्म्यं नाम तद्भिन्नत्वे सति तदभेदेन प्रतीयमानत्वम् इति निष्कर्षः विगतेषु पाठेषु कृतः भवता ज्ञातश्च। एवञ्च तद्भिन्नत्वे सति तदभेदेन प्रतीयमानत्वमिति कथनेन भेदस्यैव वास्तविकत्वात् अभेदस्य च आरोपितत्वात् न पूर्वोक्तदोषः इति तस्य परिहारोऽपि प्रायशः विगतेषु पाठेषु आगतः पुनरत्र स्मार्यते। अतः आरोपिताभेदघटितमेव तादात्म्यं स्वीकर्तव्यम् इति निरूपितं विगते पाठे। किन्तु पाठेऽस्मिन् नागेशः वास्तवाभेदघटितं तादात्म्यमिति स्वीकारेऽपि क्षतिर्नास्ति इति निरूपयति। यतोहि शब्दार्थौ द्विविधौ बाह्यौ बौद्धौ चेति इति नागेशस्य सिद्धान्तः वर्तते। तत्र बाह्यः शब्दः बाह्यः अर्थः इति विषये चर्चैव नास्ति, सर्वानुभवसिद्धोऽयं विषयः। किन्तु शब्दोऽपि बौद्धः अर्थोऽपि बौद्धः इति बौद्धार्थविषये बौद्धशब्दविषये महती विप्रतिपत्तिर्वर्तते शास्त्रज्ञानां। तदधिकृत्य बौद्धपदार्थमधिकृत्य अग्रिमे अन्यस्मिन् प्रकरणे नागेशः स्वयं विचारयिष्यति। तदिदानीम् अस्माकम् अप्रकृतोऽयं विषयः। किन्तु प्रकृते एतावदपेक्षितं शब्दार्थौ द्विविधौ बाह्यौ बौद्धौ चेति। तत्र बाह्ययोः शब्दार्थयोर्मध्ये न तादात्म्यं प्रतीयते, अपितु बौद्धयोरेव शब्दार्थयोस्तादात्म्यं स्वीक्रियते। तयोः मध्ये विद्यमानस्य तादात्म्यस्य वास्तवाभेदघटितत्वेऽपि क्षतिर्नास्ति। यतोहि बौद्ध इत्यस्य बुद्धिदेशस्थः इत्यर्थः, न तु बुद्धौ विषय इति। यदि बुद्धौ विषय इत्यर्थः स्यात् तर्हि बाह्यस्यापि बुद्धिविषयत्वात् बौद्धः अर्थः इति स्वीकारेऽपि पुनः स एव दोषः तदवस्थः स्यात्। अतः बहिः देशस्थस्यैव अग्नेः दाहजनकत्वं दृष्टं, न तु बुद्धिदेशस्थस्य अनलस्य। तस्मात् तादात्म्यं वास्तवाभेदघटितं चेदपि न दोष इति प्रकृते पाठे निरूपयति नागेशः। बौद्धपदार्थमधिकृत्य विस्तरेण प्रकरणान्तरे निरूपयति, प्रकृते अनुपयुक्तश्चेति नात्र प्रस्तूयते। शब्दार्थयोः एवं तादात्म्यस्वीकारादेव पुरोवर्तिनं डित्थं वीक्ष्य कोऽयम् इति नामजिज्ञासया प्रश्नः क्रियते। नामजिज्ञासया कृतस्य प्रश्नस्य डित्थोऽयम् इति उत्तरं च दीयते। यदि शब्दार्थयोः तादात्म्यं न स्यात् तदा अत्यन्तभेदमादाय किन्नाम तस्य इत्येव प्रश्नस्याकारः स्यात्। उत्तरमपि डित्थ इति अस्य नाम इत्येव स्यात्। लोके तु तथा नैव दृश्यते।
तस्मात् एवं लोकव्यवहारादपि शब्दार्थयोः तादात्म्यं सिद्ध्यति। अत्रेवं शंका भवति, शब्दार्थयोः वास्तव अभेदस्वीकारे, बौद्धयोः शब्दार्थयोः वास्तवाभेदस्वीकारे अस्य अयमर्थः अस्यार्थस्य इदं पदम् इति षष्ठ्याः प्रयोगः कथं? यतोहि द्वयोः पदार्थयोः भेदे सप्त्येव षष्ठी यथा राज्ञः पुरुष इत्यादिषु दृष्टम्। नीलो घट इत्यादिषु भेदाभावः षष्ट्यभावश्च दृष्टः। एवं सति शब्दार्थयोः अभेदस्वीकारे अस्य अयमर्थः अस्यार्थस्य इदं पदम् इति षष्ठ्याः प्रयोगः कथम् इति चेत् श्रूयताम्। शब्दार्थयोः अभेदस्वीकारमात्रेण तयोर्मध्ये यः वास्तविकः स्वाभाविकः कश्चन सम्बन्धोऽस्ति स च सम्बन्धो नैव त्यज्यते, तं सम्बन्धमादाय षष्ठी च उपपाद्यते। अतएव तस्यायं वाचकः तस्यायं वाच्यः इति प्रयोगा अपि संगच्छन्ते। अत्र हरिणापि भर्तृहरिणापि वाक्यपदीये प्रतिपादितमस्ति यत् अस्यायं वाचको वाच्य इति षष्ठ्या प्रतीयते योगशब्दार्थयोः तत्त्वमप्यतो व्यपदिश्यते। पुनः श्रावयामि। अस्यायं वाचको वाच्य इति षष्ठ्या प्रतीयते योगशब्दार्थयोः तत्त्वमप्यतो व्यपदिश्यते इति। कोऽर्थः अस्याः कारिकायाः? अस्य अयं वाचकः इति षष्ठ्या शब्दार्थयोः योगः सम्बन्धः तत्त्वं वास्तविकः शब्दः सम्बन्धः। एवं योगस्य वास्तविकत्वादेव व्यपदिश्यते, गौरयमित्यभेदेन व्यपदिश्यते इति कारिकाया अर्थः। तत्कथं भेदस्य वास्तविकत्वे गौरयमित्यभेदेन व्यपदिश्यते इति कथं वाक्यपदीयकारेण उक्तम् इत्युक्ते, येन केनचित् सम्बन्धेन एवं रीत्या सम्बद्धयोरेव पदार्थयोः सामानाधिकरण्येन व्यपदेशः दृश्यते। पुरुषोऽश्वः इति परस्परम् असम्बद्धयोः कुत्रापि सामानाधिकरण्येन व्यवहारो नास्ति। तस्मात् एवं सम्बद्धयोरेव सामानाधिकरण्येन दर्शनात् सम्बन्धे सत्येव अभेदेनापि व्यपदेशः युज्यते इति कारिकाया अर्थः। एवं छात्राः, इदानीम् एतावता मया यथा उक्तम् अनेके अंशाः, यद्यपि शीर्षकं संकेतग्रहप्रक्रिया इत्यस्ति, तथापि अनेके अंशाः अस्मिन् प्रकरणे आगमिष्यन्ति इति पूर्वमेव कथितत्वात् तदन्तर्गततया तादात्म्यं वास्तव अभेदघटितम् इत्यपि भवता दृष्टम्। इदानीं मूलशीर्षकं प्रत्यागच्छामः। संकेतग्राहकनिर्णयः कः भवति, संकेतग्रहः कथं जायते इत्यादिकम् इदानीं पश्यामः। संकेतस्तु पदपदार्थयोः इतरेतराभ्यासरूपः, योऽयं शब्दः सोऽर्थः योऽयमर्थः स शब्द इति भाष्यवचनात् संकेतो नाम तादात्म्यम् इति द्वितीये पाठे एव प्रपञ्चितम्। छात्राः तत् स्मरन्ति च। तच्च तादात्म्यम् अर्थात् संकेतः अध्यासमूलकः अर्थात् अध्यासेन ज्ञाप्यः इत्यपि तस्मादेव भाष्याल्लभ्यते इत्यपि तत्रैव पाठे प्रपञ्चितञ्च। इदानीं पाठे अयं संकेतग्रहः वृद्धव्यवहाराद् भवति इति केचन दर्शनान्तरानुयायिनो ब्रुवन्ति। तन्मतं निरसितुं संकेतग्राहकः कः इति विचारः प्रस्तुतो नागेशेन। किं तदन्येषां मतम् इति चेत्, वृद्धव्यवहारात् आप्तोपदेशाच्च संकेतग्रहो भवति इति केचन, किन्तु तन्मतम् अयुक्तम्। वृद्धव्यवहारात् शक्तिग्रहो जायते न तु संकेतग्रहः, यतोहि आप्तोपदेश वृद्धव्यवहारौ संकेतपर्यायो इति नागेशसिद्धान्तः।
तर्हि स्वस्य ग्रहः स्वयमेव कथं जायेत? तस्मात् संकेतग्रहः प्रकारान्तरेणैव जायते। संकेतग्रहो नाम वृद्धव्यवहार एव, आप्तोपदेशश्च संकेत एव। तस्मात् वृद्धव्यवहारात् संकेतग्रहो जातः इति कथनम् असङ्गतमेव स्यात्। केनोक्तं वृद्धव्यवहार एव संकेतः इति केनोक्तम्, आप्तोपदेश एव संकेतः इति केनोक्तम् इति चेत् अत्रार्थे न्यायभाष्यकृदादीनां संवादः वर्तते। तथा हि न्यायसूत्रमित्थमस्ति, सामयिकत्वात् शब्दादर्थसम्प्रप्त्ययस्य इति सूत्रव्याख्यानसन्दर्भे कोऽयं समयो नाम इति प्रश्नं कृत्वा अस्य शब्दस्य इदमर्थजातमभिधेयम् अस्येदं नामधेयम् इत्यादि नियोगरूपः अस्माच्छब्दादयमर्थो बोद्धव्य इति नियोगश्चेति अकथयन् न्यायभाष्यकृदादयः। पश्यन्तु किमुक्तं तैः इति, अस्य शब्दस्य इदमर्थजातमभिधेयम् इति संकेतः इति कथ्यते न्यायभाष्यकृता। अस्य शब्दस्य इदमर्थजातमभिधेयम् इति संकेतः अर्थविशेष्यकः, अस्येदं नामधेयम् इति संकेतः पदविशेष्यकः। एतदुभयं वृद्धव्यवहारौ। एवञ्च वृद्धव्यवहारस्यैव संकेतो नाम कः इति प्रश्नं कृत्वा एतादृश वृद्धव्यवहार एव उत्तरत्वेन तत्र प्रदर्शितः। तस्मात् स्पष्टं ज्ञायते यत् वृद्धव्यवहारः संकेतपर्यायः, तस्मात् स्वेनैव स्वयं न ज्ञातुं शक्यते, अतः वृद्धव्यवहारात् संकेतग्रहो नास्ति इति। एवम् ईश्वरव्यवहारश्च अस्मात् पदादयमर्थो बोद्धव्यः इति ईश्वरसंकेतोऽपि तत्र प्रदर्शितः। किञ्च सारः अयमस्ति, समयो नाम कः इति प्रश्ने भाष्यकृता वृद्धव्यवहारः ईश्वरव्यवहारश्च प्रदर्शितः। तेन स्पष्टं ज्ञायते यत् वृद्धव्यवहारः संकेतपर्याय एव न तु संकेतग्राहकः इति। केवलं न्यायभाष्यकृतां वचनमेवत्र प्रमाणं नास्ति, वैशेषिकसूत्रं तद्व्याख्यातृवचनमप्यत्र प्रमाणं वर्तते। किं तद्वैशेषिकसूत्रं? सामयिकः शब्दादर्थप्रत्ययः इति। सामयिको नाम संकेताधीनः अर्थप्रत्ययः इति सूत्रार्थः। कोऽयं समयो नाम इत्याशङ्क्य तद्वैशेषिकसूत्रव्याख्यातृभिः समाहितं यत् नकुलदंष्ट्रा स्पृष्टाया काचिदौषधिः सा सर्पविषहन्त्री इति आप्तोपदेशः तत्र संकेतत्वेन प्रदर्शितः तद्व्याख्यातृभिः। अतः आप्तोपदेशोऽपि संकेतपर्याय एव न तु संकेतग्राहकः। एवञ्च न्यायसूत्रबलात् वैशेषिकसूत्रबलाच्च संकेतः आप्तोपदेशवृद्धव्यवहारपर्याय इति ज्ञायते। अस्माच्च संकेतात् शक्तिग्रहो भवतीति स्वीकार्यं, न तु नैयायिकोक्तरीत्या अस्माच्छब्दादयमर्थो बोद्धव्यति ईश्वरसंकेत एव शक्तिः इति। संकेतस्य शक्तिबोधकत्वेन शक्तिरूपत्वाभावात्। तथापि यदि हठात् संकेतस्य शक्तित्वस्वीकारे लोके अयमस्य शक्यः अस्य अत्रार्थे शक्तिरिति संकेतस्यापि दर्शनेन ईश्वरस्यापि तादृशः संकेतः अनुमेयः, किन्तु तस्य च संकेतस्य संकेतत्वमेव न स्यात्। कदा? यदि संकेतस्य शक्तित्वस्वीकारे। यतोहि यदि संकेत एव शक्तिश्चेत् शक्तिः पुनः शक्तिघटितः इति वक्तुं तु न शक्यते खलु। तर्हि अयमस्य शक्यः इति शक्तिघटितः संकेतः लोके दृश्यते, स्वयं स्वघटितं कथं भवितुमर्हेत्? तस्मात् शक्तिरूपस्य संकेतस्य शक्तिघटितत्वासम्भवात् संकेत एव शक्तिः इत्यसङ्गतम्। एवं सति संकेतग्राहकः कः भवति इति चेत्
पूर्वोक्तरीत्या विगतेषु प्रकरणेषु निरूपितरीत्या अभ्यास एव संकेतग्राहकः इति मन्तव्यम्। प्रियछात्राः, नागेशस्य एषा शैली वर्तते यत् स्वेनोक्तं तत्सर्वं ऋषिवचनेन वा वाक्यपदीयवचनेन वा दृढयति। तद्वत् सर्वत्राप्येवमेव तस्य शैली दृष्टा एतावत्पर्यन्तं शक्तिप्रकरणे। तद्वत् प्रकृते यदुक्तं संकेतो वृद्धव्यवहारश्च पर्यायौ न तु वृद्धव्यवहारात् संकेतग्रहः अपि तु वृद्धव्यवहारात् शक्तिग्रह एव। अर्थात् वृद्धव्यवहाररूपसंकेतग्रहात् शक्तिग्रह इति यदुक्तमेतावत् तत्रार्थे नागेशः बहूनां ऋषीणां संवादमपि प्रदर्शयति। प्रथमतः न्यायवाचस्पतिकाराणां संवादं प्रदर्शयति। इत्थमस्ति न्यायवाचस्पतिकाराणां पंक्तिः। सर्गादिभवां महर्षिदेवतानाम् ईश्वरेण साक्षादेव कृतः संकेतः तद्व्यवहाराच्च अस्मदादीनां सुग्रहः संकेत इति। पुनः शृण्वन्तु कथमस्ति पंक्तिरिति। सर्गादिभवां महर्षिदेवतानाम् ईश्वरेण साक्षादेव कृतः संकेतः तद्व्यवहाराच्च अस्मदादीनां सुग्रहः संकेत इति। महर्षिदेवतानाम् ईश्वरेण संकेतः ज्ञापितः। तेषां ऋषिदेवतानां व्यवहारात् अस्मदादीनां ईश्वरसंकेतग्रहो भवति, येन ग्रहेण शक्तिरनुमातुं शक्यते इति वाचस्पत्तिग्रन्थस्याशयः। एवञ्च अस्मात् ग्रन्थाः स्पष्टं लभ्यते यत् वृद्धव्यवहारः संकेतपर्यायः, स च संकेतः ईश्वरेण ज्ञापितः महर्षिदेवतानामिति। तदनु योगवाचस्पत्यमपि संवादिरूपेण प्रदर्शयति नागेशः। यद्बलात् ज्ञायते यत् शब्दार्थयोर्मध्ये शक्तिरूपसम्बन्धः अनादिकालाद्वर्तते, सा च शक्तिः संकेतगम्या भवति, न तु संकेतेव शक्तिरिति। तथा चोक्तं योगवाचस्पत्ये सर्वे च शब्दाः सर्वार्थाविधानसमर्थाः इति सर्वैरर्थैः शब्दानां सम्बन्धः। सर्वैरर्थैः शब्दानां सम्बन्धः ईश्वरसंकेतस्तु प्रकाशकः इति। सर्वार्थाविधानसमर्था इत्यस्य सर्वार्थनिरूपितशक्तिमन्त इत्यर्थः। शब्देषु विद्यमानायाः शक्तेः ईश्वरसंकेतः प्रकाशक इति स्पष्टमेव योगवाचस्पत्ये उक्तमस्ति। एवं रीत्या शब्दे अर्थनिरूपितायाः शक्तेः नित्यत्वस्वीकारात् संकेतस्य तादृशशक्तिप्रकाशकत्वस्वीकारात् शक्तेश्च पदपदार्थसम्बन्धत्वस्वीकारादेव वैयाकरणा अपि नित्यशब्दार्थसम्बन्ध इति स्वीकुर्वन्ति। तथा चोक्तं वाक्यपदीये नित्या शब्दार्थसम्बन्धाः समाम्नाताः महर्षिभिः सूत्राणां सानुतन्त्राणां भाष्याणां प्रणेतृभिरिति। कारिकार्थस्तु स्पष्ट एवेति नैवात्र विवरणं क्रियते। इदानीम् एतावत्पर्यन्तं ऋषीणां संवादः प्रदर्शितः। तत्र प्रदर्शिते ऋषीणां संवादे प्रसङ्गवशात् कश्चन प्रश्नः उदेति यत् योगवाचस्पत्युक्तरीत्या शब्दार्थयोः सम्बन्धस्य नित्यत्वं स्वीकुर्मः, ईश्वरसंकेतस्य तत्प्रकाशकत्वं च स्वीकुर्मः, किन्तु सर्वेषां शब्दानां सर्वार्थाविधानसामर्थ्यं कथं स्वीकर्तुं शक्यते? तथा सति सर्वेभ्योऽपि शब्देभ्यः सर्वार्थविषयकप्रतीतिरपि स्यादित्याक्षेपः स्यात्। सत्यं खलु? यदि सर्वे शब्दाः सर्वार्थाविधानसमर्थाः तर्हि सर्वेभ्योऽपि शब्देभ्यः सर्वार्थविषयकप्रतीतिर्भवतु, घटशब्दात् पटविषयकप्रतीतिर्भवतु इति प्रश्नः अवश्यम् उदेत्येव। इति प्रश्ने उच्यते शब्दानां सर्वैः अर्थैः सह सम्बन्धः
योगिगम्य एव न अस्मदादि साधारणपुरुषगम्यः इति न दोषः। शब्दानाम् अर्थैः सह नित्ये सम्बन्धे सत्यपि शब्दः सर्वान् प्रति अर्थोपस्थितिं न जनयति, अपितु ज्ञात एव सम्बन्धः अर्थोपस्थितिं जनयति। येन शब्दार्थयोर्मध्ये सम्बन्धः ज्ञातः तेनैव पुरुषेण अर्थः उपस्थाप्यते च। एवञ्च योगिना ज्ञातोऽयं सम्बन्ध इति योगिनं प्रति शब्दः सर्वार्थविषयकबोधं जनयेत्। अस्माभिस्तु शब्दानां सर्वार्थैः सह सम्बन्धे सत्यपि स च सम्बन्धो न गृहीत इति घटशब्दः न अस्मान् प्रति पटविषयकबोधं जनयति इति न कश्चित् दोषः। यतः सर्वशब्दाः सर्वार्थवाचकाः इति प्रसङ्गः आगतः, तत्प्रसङ्गे प्रासङ्गिकं विचारान्तरमप्युपस्थापयति नागेशः। मया पाठस्य आरम्भे एव प्रतिज्ञातं यत् पाठेऽस्मिन् बहूनां विषयाणां प्रसङ्गात् शीर्षकमेव निर्धारयितुं न शक्यते इति। तदनुसृत्य प्रकृते योगिनां परारूपवाचः प्रत्यक्षत्वविचारः प्रवृत्तः। प्रकृतपाठस्य परारूपवाचः प्रत्यक्षत्वविचारस्य च कः सम्बन्धः, का च सङ्गतिः इति प्रश्नास्तु छात्रान् बाधते एव। तस्मात् का सङ्गतिरिति कथयामि। प्रकृतपाठस्य परारूपवाचः प्रत्यक्षत्वविचारस्य च का सङ्गतिरिति चेत् उच्यते सर्वेषां शब्दानां सर्वार्थवाचकत्वमस्ति इति योगवाचस्पत्यबलात् भवता ज्ञातम्। सर्वैरर्थैः सह सम्बन्धः नित्योऽस्ति, तथापि स च सम्बन्धः योगिनामेव गम्यः, अतः तेषामेव सर्वशब्दात् सर्वविषयकप्रतीतिः इति इदानीमेव प्रतिज्ञातञ्च। तत्र सन्दर्भे ग्रन्थकृता उक्तं यत् योगिनामेव योगबलेन उभयरूपपराप्रत्यक्षात् सर्वार्थविषयकप्रतीतिश्च जायते इति। एवञ्च अस्यां पङ्क्तौ पराप्रत्यक्षादिति यदुक्तं तत्र परापदेन स्फोटरूपं विवक्षितं। तत्र स्फोटस्य योगिनां कथं प्रत्यक्षत्वम् इति विचारः आरब्धः ग्रन्थकृता। एवं रीत्या प्रसङ्गवशात् योगिनां कथं सर्वार्थविषयकप्रत्यक्षं जायते इति विचारः प्रकृते पाठे ग्रन्थे उपपादितः, स च अंशः अत्र मया इदानीं विव्रियते। एवञ्च पूर्णतया प्रासङ्गिकमेव एतत् कथनं। योगिनां पराप्रत्यक्षादित्यस्य परारूपवाक्प्रत्यक्षादित्यर्थः। तस्याः परारूपायाः वाचः योगबलेन प्रत्यक्षे तत्कार्यभूतानां शब्दानां प्रत्यक्षत्वेपि अर्थाप्रत्यक्षत्वेन सम्बन्धिद्वय ज्ञानाभावात् कथं सम्बन्धप्रत्यक्षं तेषाम् इति प्रश्नः अवश्यं तत्र उदेति। नागेशेन तावत् स्वपङ्क्तौ लिखितम् उभयरूपपराप्रत्यक्षात् योगिनां सर्वार्थविषयकप्रतीतिः इति। तत्र परारूपाया वाचः योगबलेन प्रत्यक्षं कथं जायते, यतोहि तत्र शब्दानां प्रत्यक्षत्वं भवतु, परारूपायाः वाचः प्रत्यक्षत्वे तत्कार्यभूतानां शब्दानां प्रत्यक्षत्वं भवतु नाम, किन्तु योगिनां सर्व अर्थविषयकप्रत्यक्षं कथं जायते। एवञ्च अर्थविषयकप्रत्यक्षत्वाभावे सम्बन्धिद्वयप्रत्यक्षाभावात् शब्दार्थयोर्मध्ये विद्यमानस्य सम्बन्धस्यापि प्रत्यक्षत्वं न स्यात् इति प्रश्नः इदानीम् अवशिष्टोऽस्ति। इति चेत् तत्र कथ्यते नामरूपे व्याकरणवाणी इति श्रुत्या। कीदृशी श्रुतिः? नामरूपे व्याकरवाणी इति श्रुत्या शब्दार्थयोः ब्रह्मरूपत्वेन उभयरूपत्वं परारूपवाग्ब्रह्मणः इति प्रतिपादितं वर्तते। स्फोटात्मक ब्रह्मण एव शब्दात्मकम् अर्थात्मकं च जगत् कार्यम् इति तदर्थः। कारणाच्च अभिन्नं कार्यम् एवञ्च
तदभिन्नाभिन्नस्य तदभिन्नत्वमिति नियमेन शब्दाभिन्ना परा वाक् तदभिन्नः अर्थः अतः शब्दाभिन्नोऽर्थ इति शब्दार्थयोः अभेदोऽपि सिद्ध्यति। तथा च एकस्य प्रत्यक्षे उभयोरपि प्रत्यक्षत्वात् सम्बन्धस्यापि प्रत्यक्षत्वं योगिनाम्। ननु परारूपवाचः इदानीमुक्तरीत्या शब्दार्थ उभयात्मकत्वे योगिनां शब्दप्रत्यक्षे सति तदभिन्नार्थप्रत्यक्षमपि जायते इत्यादि रीत्या सम्बन्धप्रत्यक्षं योगिनाम् उपपादयितुं शक्यते। किन्तु तत्रैव किं प्रमाणम् इति आशङ्कायां वाक्यपदीयमुद्धरति ग्रन्थकर्ता। तथा चोच्यते वाक्यपदीये क्रियाशक्तिप्रधानायाः शब्दशब्दार्थकारणं प्रकृतेः बिन्दुरूपिण्याः शब्दब्रह्माभवत्परा। क्रियाशक्तिप्रधानायाः शब्दशब्दार्थकारणं प्रकृतेः बिन्दुरूपिण्याः शब्दब्रह्माभवत्परा इति। शब्दः शब्दार्थः शब्दशब्दार्थकारणं यत् शब्दब्रह्म वर्तते अर्थात् परारूपवाक् तत् क्रियाशक्तिप्रधानायाः बिन्दुरूपिण्याः प्रकृतेः अभवत् इति कारिकायाः अन्वयः। कारिकाया अर्थस्तु शब्द तदर्थकारणं शब्दब्रह्म क्रियाशक्तिप्रधानायाः बिन्दुरूपिण्याः प्रकृतेः सांख्यसिद्धायाः गुणत्रयात्मिकायाः अभवत् इति। अयं भावः ब्रह्म द्विविधं मायोपहितं सगुणं माय अनुपहितं निर्गुणञ्च। तत्र सगुणं ब्रह्म जगदुपादानमिति मते प्रकृते श्लोके बिन्दुरूपिण्याः इत्यत्र बिन्दुपदेन ब्रह्मणो ग्रहणम्। सांख्योक्तप्रकृतेः जगदुपादानत्वे तु प्रकृतिरेव बिन्दुपदवाच्या भवति। सा च बिन्दुपदवाच्या प्रकृतिः क्रियाप्रधाना रूपान्तरेण परिणमनशीला। ततएव बिन्दुपदवाच्यायाः परावागात्मकं शब्दब्रह्म अभवत् इति कारिकाया अर्थः। ततश्च परात्मकात् शब्दब्रह्मणः क्रमेण नामस्थूलात्मकं जगदभूदित्यर्थः। एवञ्च अस्माद् वाक्यपदीयग्रन्थात् स्पष्टमेव ज्ञायते यत् परारूपवाचः शब्दब्रह्मत्वं ततश्च नामरूपात्मकजगतः उत्पत्तिश्च। अतः पूर्वोक्तरीत्या योगिनां प्रत्यक्षोपपादनं युज्यत एव। इदानीम् एका शङ्का उदेति, अस्तु एतावत्पर्यन्तं यत् प्रतिपादितं योगानां परारूपवाक्प्रत्यक्षात् तदभिन्न अर्थप्रत्यक्षमपि भवति, तदभिन्न कार्यभूतशब्दप्रत्यक्षमपि भवति इत्यादिकं सर्वं स्वीकुर्मः। किन्तु शब्दब्रह्म तावत् यद्वर्तते तद् नित्यम् इति काचन प्रथा वर्तते। भवता अस्मिन् प्रसङ्गे वाक्यपदीयकारिकानिरूपणावसरे बिन्दुरूपिण्याः प्रकृतितः शब्दब्रह्माभवत् इति व्याख्यातम् अस्माभिः। तर्हि अभवत् इत्युक्ते यत् जन्यं तत् अनित्यमिति व्याप्तिबलात् परारूपवाच अनित्यत्वं स्यात्। नित्यत्वं खलु वक्तव्यम् इति तस्य नित्यत्वानित्यविचारः प्रसङ्गवशात् अत्र नागेशेन अस्मिन् पाठे कृतः। पूर्वोक्तरीत्या इदमपि पूर्णतया प्रासङ्गिककथनमेव। परावाचः नित्यत्वसमर्थनस्य प्रकृतग्रन्थस्य च का सङ्गतिरिति चेत् यदा योगिनां परावाक्प्रत्यक्षत्वोपपादनसन्दर्भे परावाचस्वरूपं प्रदर्शितं बिन्दुरूपिण्याः प्रकृते शब्दब्रह्मा भवदिति तदा इयमाशङ्का भवति यत् शब्दब्रह्मणः प्रकृतेः उत्पत्तिस्वीकारे यज्जन्यं तदनित्यमिति व्याप्त्या शब्दब्रह्मणः अनित्यत्वं स्वीकर्तव्यमापतितं। तच्च सिद्धान्तविरुद्धम्। अतो नित्यत्वम् उपपादयितुं प्रयतते ग्रन्थकर्ता। तस्य प्रकृतपाठस्य च एषैव संगतिः।
परावाचः शब्दब्रह्मणः प्रकृतेः उत्पत्तिस्वीकारेऽपि न तस्य अनित्यत्वप्रसङ्गः। यतोहि अस्य प्रवाहनित्यता स्वीकारात्। सर्गादौ उत्पाद्य प्रलयान्तं यावत् स्थित्या घटादिवत् मध्ये नाशासंभवेन सापेक्षनित्यत्वस्वीकारात् न दोषः। शब्दब्रह्मणः नित्यत्वे न केवलं युक्तय एव प्रमाणम् अपितु श्रुतयोऽपि वर्तन्तेति बह्वीः श्रुतिरुल्लिखति नागेशः। तत्रैव प्रसंगे परावाचः नित्यत्वसमर्थनपरप्रसंगे एव वाचः शब्दब्रह्मणः परापश्यन्ति मध्यमा वैखरी इति शब्दप्रभेदानपि प्रदर्शयति। एकैकां श्रुतिं पश्यामः। तथा च श्रुतयः इत्थं वर्तन्ते। सूक्ष्मामर्थेन अप्रविभक्ततत्त्वाम् एकां वाचमभिष्यन्दमानां तामन्ये विदुरन्यामिव च नानारूपामात्मनि सन्निकृष्टां प्राणापानान्तरे देवी वाग्वै नित्यं स्मतिष्ठति। स्थानेषु विवृतो वायौ कृतवर्णपरिग्रह वैखरी वाक्प्रयोक्तॄणां प्राणवृत्तिनिबन्धनी केवलं बुद्ध्युपादानक्रमरूपानुपातिनी प्राणवृत्तिमनुक्रम्य मध्यमा वाक् प्रवर्तते। अविभागातु पश्यन्ति सर्वतः संहृतक्रमा स्वरूपज्योतिरेवान्तः पराभागनपायिनी इति। एतासां श्रुतीनाम् अर्थस्तु इत्थं ज्ञातव्यः। प्रथमश्रुतिं पश्यन्तु। सूक्ष्मां सूक्ष्मरूपामित्यर्थः। अर्थेन न प्रविभक्तम् अर्थात् भिन्नं तत्त्वं यस्याः तां सूक्ष्मरूपामिति। सा च सूक्ष्मरूपा वाक् एकैव किन्तु उपाधिभेदात् भिद्यते इत्याशयेन श्रुतौ एकामिति शब्दः प्रयुक्तः। अभिष्यन्दमानाम् इत्यस्य शब्दार्थरूपविशेषेण अभिव्यज्यमानाम् इत्यर्थः। एवञ्च एकैव श्रुतिः एकैव वाक् शब्दार्थरूपेण अभिव्यज्यते इत्यर्थः पर्यस्यति। अन्ये ताम् एकाम् अन्यामिव भिन्नरूपामिव आत्मनि चित्ते सन्निविष्टां विदुः जानन्ति। एवम् एकापि वाक् उपाधिभेदेन भिद्यते। ये एतद्रहस्यं न जानन्ति ते नानारूपामिव पश्यन्ति इति प्रथमश्रुतेरर्थः। श्रुत्या वाचः एकत्वप्रतिपादनेनैव नित्यत्वमपि प्रतिपादितं भवति। अतः भवत्येषा श्रुतिः वाचो नित्यत्वप्रदर्शने प्रमाणम्। अनन्तरं याः श्रुतयोऽत्र प्रदर्शिताः ताः वाचः परापश्यन्ति इत्यादि भेदप्रदर्शनपराः। तथा हि एवं भूता वाक् चतुर्विधा परापश्यन्ति मध्यमा वैखरी इति। एवं भूता वाक् नाम एवं प्रथमश्रुतौ यदुक्तं शब्दार्थविशेषरूपेण अभिविद्यमाना वाक्या वर्तते सा चतुर्विधा वर्तते। परा पश्यन्ति मध्यमा वैखरी इति। अत्र उत्तरोत्तरत्वं स्थूलत्वं बोध्यं। स्थूलक्रमेणैव तासां स्वरूपाणि अत्र प्रदर्शितानि। सर्वप्रथमं स्थूलतमां वैखरीं विवृणोति प्राणापानेत्यादिना। तस्य अयमर्थः सर्वेषां प्राणिनां प्राणापानवायुवोरन्तरे मध्ये वाग्रूपादेवी नित्यं तिष्ठति स्म। प्रयोक्तॄणां प्राणवृत्तिनिबन्धिनी प्राणव्यापाराभिव्यक्ता सैव वाक् स्थानेषु कण्ठादिषु वायौ विवृते विवर्तरूपतां प्राप्ते सति कृतवर्णपरिग्रहा भवति। ककारादिवर्णरूपा परश्रवणग्राह्या वैखरी इत्युच्यते। मध्यमावाचं विवृणोति केवलमित्यादिना। प्राणवायुवृत्तिव्यापारमनुसृत्य तत्तच्छब्दविशेष तत्तदर्थविशेषोल्लिखिन्या बुद्ध्या विषयीकृता परश्रवणग्रहणयोग्या सूक्ष्मा मध्यमा इत्युच्यते। अविभागेत्यादिना पश्यन्ती वाचं विवृणोति। अविभागा कार्यकारणविभागरहिता
सर्वतः संहृतक्रम वर्णक्रमरहिता योगिनां समाधौ सविकल्पकज्ञानविषयीभूता वाक् पश्यन्तीति शब्देन अभिधीयते। अंतः मूलाधारे स्वरूपज्योतिः अनपायिनी अर्थात उक्तरीत्या सूक्ष्मरूपा नित्यावाग्या वर्तते सा पराशब्देनाभिधीयते इति श्रुतीनाम् अर्थः। एताभिः श्रुतिभिः स्पष्टमेव प्रतिपाद्यते यत् परारूपवाचो नित्यत्वमिति। अतः तस्याः प्रकृतितो उत्पत्तिर्नाम व्यवहारनित्यत्वं स्वीकर्तव्यम् इति सिद्धान्तः। प्रिय छात्राः, अस्य पाठस्य अयम् अन्तिमः अंशः यत् एतावता प्रयासेन शब्दस्य नित्यत्वं साधितं, तथा सति प्रसंगसंगत्या शब्दस्य नित्यत्वप्रतिपादके ग्रन्थान्तरे कैयटव्याख्यायां दोषमाशङ्क्य परिहरति नागेशः। तथा च अयं प्रसंगः एवं वर्तते। सिद्धे शब्दार्थसम्बन्धे इति एकं वार्तिकम्। तत्र सिद्धशब्दः नित्यपर्यायः। कुत्र कुत्र तस्य अन्वयः इति प्रश्ने शब्दे अर्थसम्बन्धे इत्यत्र नित्यत्वार्थकसिद्धशब्दस्य अन्वयः इति कश्चन पक्षः। तत्र आशङ्का कृता यत् शब्दस्य नित्यत्वात् भवतु सिद्धे शब्दे इति अन्वयः, किन्तु अर्थस्य अनित्यत्वात् अर्थेन सह सम्बन्धस्याप्यनित्यत्वं स्यात्। तथा सति सिद्धे अर्थसम्बन्धे इति अन्वयः कथं युज्यते इति। तत्प्रसंगे योग्यतालक्षणसम्बन्धः इत्यादिना कैयटेन तादात्म्यरूपाया योग्यता तदात्मकः सम्बन्धः इति समाहितम्। अर्थस्य अनित्यत्वे तेन सह विद्यमानस्य तादात्म्यस्यापि अनित्यत्वावश्यं भावित्वात् कथं तादात्म्यस्य नित्यता प्रतिपादिता कैयटेन इति आक्षेपः। अत्रोच्यते योग्यतालक्षण इत्यस्य तादात्म्यव्यङ्ग्यः कारणतावच्छेदकीभूतः धर्मः सम्बन्धः शक्तिरिति तदर्थः। स च नित्यः शब्दस्य नित्यत्वेन तन्निष्ठकारणतावच्छेदकधर्मस्यापनित्यत्वौचित्यात् अतो न कश्चित् दोषः। प्रिय छात्राः, एतावता अयं पाठः समाप्तिं गच्छति। समापनात् प्राक् सिंहावलोकनन्यायेन संक्षेपेण अस्य पाठस्य सारं पश्यामः। पाठोऽयम् एकं विषयम् अवलम्ब्य न प्रवृत्तः, अपि तु प्रासङ्गिकविचाराः अधिकाः सन्ति अस्मिन् पाठे। अग्निशब्दोच्चारणे दाहापत्तिवारणाय तादात्म्यम् आरोपिताभेदघटितं स्वीकर्तव्यम् इति विगते पाठे निरूपितं, किन्तु प्रकृते पाठे शब्दार्थयोरुभयोरपि बौद्धत्वं स्वीकृत्य बुद्धो विद्यमानयोः तादात्म्यस्वीकारात् न दाहापत्तिः। अतः वास्तवाभेदघटिततादात्म्यस्य स्वीकारेऽपि क्षतिर्नास्ति इति निरूपणेन पाठोऽयम् आरब्धः। तदनु वृद्धव्यवहारात् आप्तोपदेशाच्च संकेतग्रहो भवति इति केषाञ्चन मतमनूद्य दूषितम्। संकेतः वृद्धव्यवहारः आप्तोपदेशश्च पर्यायाः। अतः येभ्यो न संकेतग्रहो भवति अपि तु शक्तिग्रह एव भवति। अत्रार्थे सामयिकशब्दादर्थसम्प्रप्तयः इति वैशेषिकसूत्रं न्यायभाष्यकृतां वचनं प्रमाणत्वेन प्रदर्शितम्। तदनु च उक्तार्थे न्यायवाचस्पत्यस्य योगवाचस्पत्यस्य च संवादः प्रदर्शितः। तत्सन्दर्भे योगिनां सर्वेभ्योऽपि शब्देभ्यः सर्वार्थविषयकप्रतीतिः कथं जायते इत्याशङ्क्य परावाचः शब्दार्थ उभयरूपत्वात् योगबलेन शब्दप्रत्यक्षे जाते तदभिन्नस्य अर्थस्यापि प्रत्यक्षं सम्भवत्येवेति निरूपितम्। तत्र च सन्दर्भे परावाचः प्रसंग आगतः इति श्रुतिस्मृतिप्रमाणाभ्यां सविस्तरं शब्दब्रह्मणश्च परावश्यन्ति मध्यमा वैखरी इति भेदाः वर्णिताः। एते पाठस्यास्य सारभूताः अंशाः। एते सर्वेप्यंशाः छात्रैः सम्यक् गृहीताः इति विश्वस्य अयं पाठः विरम्यते। नमस्कारः।